कोटिप्रयासोऽसुर बालका हरेरुपासने स्वे हृदि छिद्रवत्सतः अस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः। भागवते प्रह्लादः स्वस्य मित्राणि असुरबालकान् एवम् उपदिशति। हे असुरबालकाः, सर्वदा हृदयाकाशे भगवन्तं हरिम् उपाध्वम्। सः भगवान् सर्वेषां देहिनाम् आत्मा अन्तर्यामी, अपि च द्वासुपर्णा इत्यादि श्रुत्युक्तदिशा सखा अपि। एवं सर्वेषां जीविनां हृदयाकाशे सामान्यतः वर्तते अयं परमात्मा। एवं रीत्या सामान्यतः वर्तमानस्य तस्य उपासने कः अतिप्रयासः, किम् अतिकष्टं वर्तते? न किमपि। भगवान् सर्वेषाम् अस्माकं हृदयाकाशे वर्तते इति विषयस्य, स एव उपास्यः इति विषयस्य च शास्त्रेण प्रतिपादनस्य आवश्यकता का वर्तते? न किमपि। सर्वेषां देहिनां सामान्यतः हृदयाकाशे वर्तमानत्वेन न कस्यापि अत्र प्रयासः वर्तते। अस्मिन् विषये शास्त्राणां गुरुमुखेन अध्ययनस्यापि आवश्यकता न वर्तते। तथापि मन्दाः मनुष्याः अस्मिन् लोके एनं परमात्मानं नैव पूजयन्ते, किन्तु विषयभोगे एव आसक्ताः दृश्यन्ते। सर्वेप्येते पदार्थाः ये अस्मिन् सांसारिकजीवने अस्माभिः प्राप्यन्ते, पतिपत्न्यादयः, धनादीनि, पशुसम्पत्, पुत्रादि संपत्, गृहमन्दिरादीनि, भूमि प्रभुत्वम्, अश्वगजादि संपत्, सर्वेप्येते पदार्थाः क्षणभङ्गुरायुषः, अनित्याः, अशाश्वताः, अपि च स्वभावत एव सर्वेप्येते चञ्चलाः। अयं मर्त्यः अपि मरणशील एव। मरणशीलस्य अस्य नरस्य एते चञ्चलस्वभावाः पदार्थाः कियत् प्रियं कुर्युः इति सर्वैरपि नरैः मनसि चिन्तनीयम्। अत एव यदा सर्वेषाम् अस्माकं हृदयावकाशे भगवान् अस्ति इति सामान्यमेतत् तत्त्वं यदा अवगतं, तदैव भगवतः पूजा प्रारम्भणीया। एतां पूजां कर्तुं देवालयं प्रति नैव गन्तव्यमस्ति। काष्ठशिलादि निर्मितेषु विग्रहेषु आवाहनविसर्जनयोः आवश्यकतापि नास्ति। अभिषेक धूप दीप नैवेद्यादि रूपायाः पूजायाः अपि आवश्यकता अत्र न दृश्यते। सर्वेपि पामराः पंडिताश्च हृदयावकाशे वर्तमानस्य भगवतः पूजां कर्तुं शक्नुवन्ति।
देवालयादिषु च पूजकाः अर्चकाः केचन अन्ये भवन्ति। अन्ये भक्ताः अर्चकैः क्रियमाणां पूजां केवलं द्रष्टुं शक्नुवन्ति। दूरत एव नमस्कारमपि भगवते समर्पयितुं प्रभवन्ति। अस्यां हृदयावकाशे वर्तमानस्य भगवतः पूजायां तु एतानि कष्टानि नैव भवन्ति। सर्वेपि भक्ताः अत्र पूजकाः। आत्मनिस्थो हरिः पूज्यः आत्मनामा अशनादिकैः इति 11 स्कन्द भागवत तात्पर्ये भागवत तात्पर्यकारेण अभाणि। आत्मनि सर्वेषामस्माकं हृदये वर्तमानस्य भगवतः आत्मशब्दवाच्यस्य पूजा अशनादिकैः करणीया। सर्वैरस्माभिः प्रत्यहं स्नानं भोजनं निद्रादिकं तु क्रियते एव। एतान्येव जीवनावश्यककर्माणि भगवतः पूजारूपाणि इति मत्वा तस्मै भगवते समर्पणीयानि। आत्मनामा भगवान् अशनादिकैः। भोजनादिकं तु सर्वैरपि क्रियते एव। श्रवणमननादिकं पठनादिकं महाकार्यं कदाचित् क्रियते, कैश्चित् क्रियते, कदाचित् न क्रियते, कैश्चित् न क्रियते। तथापि भोजनं तु आहार निद्रा भय मैथुनानि सामान्यमेतत् पशुभिः नराणाम्। तिर्यग्जन्तुभिः मनुष्यैश्च आहारस्वीकारः निद्रा मैथुनम् इत्यादि कार्याणि सामान्यत एव क्रियन्ते। एतान्येव कर्माणि भगवतः पूजारूपत्वेन यदि समर्प्यन्ते तदा संसारादस्मात् जीवं तारयन्ति। एतेषां सर्वसामान्यानां विषयाणां ज्ञाने आचरणे च शास्त्राणाम् आवश्यकता तु न भवति इति भागवतं वदति। सामान्यतः किं विषयोपपादनैः इति। प्रसङ्गेऽस्मिन् कञ्चन अन्यं श्लोकम् अनुशासनपर्वणि पठ्यमानं स्मराम्यहम्। तस्मात् त्वं गहनान् सर्वान् त्यक्त्वा शास्त्रार्थविस्तरान् अनन्यचेताः ध्यायस्व नारायणमजं विभुम्। अनेकानि शास्त्राणि ऋषिभिः ज्ञानिभिश्च संरचितानि दृश्यन्ते। तेषु शास्त्रेषु अनेके गहनाः रहस्यगर्भिताः विषयाः अपि प्रत्यपाद्यन्ते। यदि त्वं पामरः अल्पबुद्धिः बालः तान् गहनान् विषयान् अधिगन्तुं नैव शक्नोषि तर्हि मा शुचः अनन्यचेताः ध्यायस्व अजम् उत्पत्तिरहितं नारायणं विभुं सर्वत्र व्याप्तं नारायणं अनन्येन मनसा ध्यायस्व। स एव एवं रीत्या ध्यातः त्वां संसारादस्मान् मोचयिष्यति इति भारतभागवतयोः उपदिष्टम् इमं सुन्दरं सन्देशं सर्वेपि पामराः पण्डिताश्च सुलभतया ज्ञातुं शक्नुवन्ति। ज्ञात्वा च अतिसुलभतया स्वान्तरवर्तिनं नारायणं पूजितुमपि प्रभवन्ति इति आत्मार्पणमस्तु।